लक्षणा मर्दिनी द्वन्द्वी द्वन्द्ववृन्द निषेविणी खेलाध्वजा भगवती भवद्वार विमोचिनी आशु प्रसन्ना विमला विरहानलनाशिनी कीर्णा विभिन्न भरणी चन्द्राभा पञ्चसंहिता बलशाली जवनिका कणिका कर्णिकार्चिता खबी च तीक्ष्णरूपा च मोहिनी मायिनी तथा अरूपा बहुरूपा च विश्वरूपा सकामना नीतिज्ञानीति शास्त्रस्था केशवानन्ददायिनी सुकेशा मञ्जुकेशा च हारिणी हरिणेक्षणा वन्यानावेश्वरी श्रेष्ठा ज्येष्ठा शोको विनाशिनी।